శృతిస్మృతి పురాణానాం ఆలయం కరుణాలయం నమామి భగవత్పాద శంకరం లోకశంకరం. అపార కరుణాసింధుం జ్ఞానదం శాంతరూపిణం శ్రీచంద్రశేఖర గురుం ప్రణమామి ముదాన్వహం. हरिः ॐ आनो भद्राः करतवो जन्तु विषवातो दब्धासो अपरीतास उद्भिदाः देवानो जाता सदामिद्वृधे आसन्नपरायुवो रक्षितारो दिवे दिवे देवानां भद्रासु मातृजूयातान् देवानाग्गुरातिरभिनो निवर्तताम् देवानाग्गो सख्यामुपासे धीमाभयन् देवान आयुः परतिरन्तु जीवसे तान् पूर्वयानि विदाहुमहे भयं भगं मितरामदितिं दक्षामशरीधम् अर्जामणं वरुणग्गो सोममशविना सरस्वतीनः सुभगामयस्कारता तन्नवातो मयो भुव्वातु भेखजन्तन्माता पृथिवी तत्पिता द्यौः तद्ग्रावाणः सोमसुतो मयो भुवस्तादशविना शरेणुतन् धिषण्याजुवम् तामीशानञ्जागातस्तस्थो खसपातिन्धियञ्जिन्नवामावासे हूमहे वयम् पूखानो जाता वेदसामसद्वृधे रक्षिता पायुरदब्धा स्वस्तये स्वस्ति न इन्द्रो वृद्धशरावाः स्वस्ति नः पूखा विषवावेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टानेमिः स्वस्ति नो बृहस्पतिर्दधातु प्रेखादशवा मारुताः प्रश्निमातराः सुभञ्जावानो विदथे खुजगमयः अग्निजिह्वा मानवः सूरचक्षासो विषवेनो देवा अवचागमन्निः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्ये माक्षाभिर्जतराः स्थिरैरङ्गैस्तुष्टुवाग्मुसस्तनूभिर्व्याशे माहि देवाहि तञ्जदायुः शतमिन्नु शरदो अन्ति देवा जतरा नश्चकरा जरासन्तानूनाम् पुतरासो जतरा पितरो भवन्ति मानो मध्यारीरिखता युर्गन्तोः आदितिर्दियौरादितिरन्तरिक्षमादितिर्माता स पिता स पुतरः विषवे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जानितवम् द्यौः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोखदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः
शान्तिर्ब्रह्म शान्तिः सर्वज्ञो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि जातो यातः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः हरिः ओम्।